श्रीदुर्गासप्तशती अथ प्रथमचरित्रम् श्रीदुर्गासप्तशती अथ प्रथमचरित्रम् प्रथमचरित्रस्य ब्रह्मा ऋषिः महाकालीदेवता गायत्री छन्दः नन्दाशक्तिः रक्तदन्तिका बीजम् अग्निस्तत्त्वं ऋग्वेदस्वरूपं प्रीत्यर्थं प्रथमचरित्रजपे विनियोगः प्रथमचरित्रस्य ब्रह्मा ऋषिः महाकाली देवता गायत्रीच्छन्दः नन्दाशक्तिः रक्तदन्तिका बीजम् अग्निस्तत्वम् ऋग्वेदस्वरूपम् श्रीमहाकाली प्रीत्यर्थं प्रथमचरित्रजपे विनियोगः श्रीमहाकाली स्त्रिनयना सर्वाङ्गभूषावृता या हम् तुम् मधुपैटभौ जलजभूस्तुष्टावसुप्ते हरौ नीलाशद्युतिमास्य पादशका सेवे महाकालिका प्रथमोऽध्यायः मधुकैटभवदः ॐ ऐं मार्कण्डेय उवाच अथ प्रथमोऽध्यायः मधुकैटभवदः ॐ ऐं मार्कण्डेय उवाच सावर्णिसूर्यतनयो यो मनुः कथ्यतेष्टमः निशामय तदुत्पत्तिं विस्तराद् मम सावर्णस्सूर्यतनयो यो मनः कथ्यतेष्टमः निशामय तदुत्पत्तिं विस्तराद् गदतो मम महामायानुभावेन यथा मन्वन्तराधिपः स बभूव महा रवेः महामायानुभावेन यथा मन्वन्तराधिपः स बभूव महाभागस् सावर्णस्तनयो रवेः स्वारोचिषेऽन्तरे पूर्वं चैत्रवंशसमुद्भवः सुरथो नाम राजा भूत समस्ते क्षितिमण्डले स्वारोचिषेन्तरे पूर्वन् चैत्रवंशसमुद्भवः सुरथो नाम राजा भूत् समस्ते क्षितिमण्डले तस्य पालयतः सम्यक् प्रजाः पुत्राणि बभुवु शत्रवो भूपः कोलाविध्वंसि सिनस्तदा। तस्य पालयतः सम्यक् प्रजापुत्रानि वौ रसान् बभूवशत्रवो भूपा कोलाविध्वंसिनस्तदा तस्य तैरभवद्युद्धमतिप्रबलदण्डिनः न्यूनैरपि सतैर्युद्धे कोलाविध्वंसिभिर्जितः तस्य तैरभवद्युद्धमतिप्रबलदण्डिनः न्यूनैरपि स तैर्युद्धे कोलाविध्वंसिभिर्जितः ततः स्वपुरमायातो निजदेशाधिपो भवत् आक्रान्तस्स महाभागस्तैस्तदा प्रबलारिभिः ततस्वपुरमायातो निजदेशाधिपो भवत् आक्रान्तस्य महाभागस्तैस्तदा प्रबलारिभिः अमात्यैर्बलिभिर्दुष्टैर्दुर्बलस्य दुरात्मभिः कोशो बलं चापहतं तत्रापि स्वपुरे ततः अमात्यैर् बलिभिर्दृष्टैर् दुर्बलस्य दुरात्मभिः कोशो बलं चापहतं तत्रापि स्वपुरे ततः ततो मृगया व्याजेन हृतस्वाम्यः स भूपतिः एकाकी हयमारुह्य जगामगहनं वनम् ततो मृगयाव्याजेन व्याजेन हृदस्वाम्यस्य भूपतिः एकाकी हयमारुह्य जगामगहनं वनम् स तत्राश्रममद्राक्षी द्विजवर्यस्य मेधसः प्रशान्तश्वापदाकीर्णं मुनिशिष्योपशोभितम् स तत्राश्रममद्राक्षी द्विजवर्यस्य मेधसः प्रशान्तश्वापदाकीर्णं मुनिशिष्योपशोभितम्